षोडशः श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगौ व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधस्त्यागशान्तिरपैशुनं दयाभूतेष्व लोलुप्त्वं मार्दवं ह्रीरचापलं तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत डम्भोद डम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं दैवीसम्पद्विमोक्षाय निबन्धायासुरीमता माशु चः सम्पदं दैवीम् अभिजातोऽसि पाण्डव दो भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थमे शृणु प्रवृत्तिञ्च निवृत्तिञ्च जनान विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिमवष्टद्भ्य नष्टात्मानोल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतोहिताः काममाश्रित्य दुष्पूरं डम्भमानमतान्विताः मोहाद्गृहीत्वा सद्ग्राहान् प्रवर्तन्ते चुचीव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्ति इदमपि मे भविष्यति पुनर्धनम् असौ मया हतशत्रुर्हनिष्ये चापरानपि ईश्वरोमहं भो ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्यो बिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचिभ्रांता मोहजालाल सवृता प्रसक्ताम भोगेशु पतं नरकेशु आत्मसंभानमदीता यजंते नाम यज्ञस्तेडंभेनाधिपूर्वकं अहंकारम बलम दर्प काम क्रोधंज संश्रुता मेहेशु प्रद्विषंतभ्यसूयका तान हम दिवशत क्रूरान संसारेषु नाधमा क्षिम्यज स्रमशुभान् आसुरी स्वे योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमाङ्गतिं त्रिविधं नरकस्येतं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः ना। नां श्रेयस्ततो यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोते न सुखं न पराङ्गतिं तस्मात् शास्त्रं ते कार्याकार्यौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति श्रीमद्भगवद्गीतायां षोडशोऽध्यायः हरिः ओ